सप्तनदी पुण्यपद्मस्तोत्रम्। सुरेश्वरार्य पूजितां महानदीषु चोत्तमां दुलोकतः समागतां गिरीशमस्तकस्थितां वदोददाकि कल्मषप्रणाशिनीं हितप्रदां विकाशिकापदे स्थितां विकासदामहं भजे। प्रदेशमुत्तरं च पुरुवंशदेश संस्पृशां त्रिवेणीसङ्गमिश्रितां सहस्ररभिरश्मिनन्दितीं विचेतनप्रपापनाशकारिणीं यमानुजां नमामि तां सुशान्तितां कलिन्दशैलजाम्बरां त्रिनेत्रदेवसन्निधौ सुगामिनीं सुधामयीं महत्प्रकीर्णनाशिनीं सुशोभकर्मवर्धिनीं पराशरात्मजस्तुतां नृसिंहधर्मदेशगां चतुर्मुखाद्रिसम्भवां सुगोधिकामहं भजे। विपञ्चकौलिकां शुभां सुजैमिनीयसेवितां सुरुगुचासुवर्णितां सदाशुभप्रदायिनीं वरां च वेदिकीं नदीं दृशद्वती समीपगां नमामि तां सरस्वतीं पयोनिधिस्वरूपिकां महासुराष्ट्र गुर्जरप्रदेशमध्यकस्थितां महानदीं भुवस्थितां सुदीर्घिकां सुमङ्गलां पवित्रसज्जलेन लोकपापकर्मनाशिनीं नमामि तां सुनर्मदां सदा सुदेवसौख्यदां विजम्बुवारिमध्यगां सुमाधुरीं सुशीतलां सुधासरित्सुदेविकेतिरूपितां पितृप्रियां सुपूज्य दिव्यमानसां च शल्यकर्मनाशिनीं नमामि सिन्धुमुत्तमां सुसत्फलैर्विमण्डिताम् अगस्त्यकुम्भसम्भवां कवेरराजकन्यकां सुरङ्गनाथपादपङ्कजस्पृशां नृपावनीं तुलाभिमासके समस्तलोकपुण्यदायिनीं पुराणिनन्दनप्रियां पुरार्णवर्णितां भजे। पठेन्नरः सदान्विमां नुतिं नदीविशेषिकाम् अवाप्नुते बलं धनं सुपुत्रसौम्यबान्धवान् महानदी निमज्जनादिपावनप्रपुण्यकं सदा हि सद्गतिः फलं सुपाठकस्य तस्य वै।